आरभामि। सर्वेभ्यः प्रणामाः। गणादादिऋषिभ्यो नमः। अद्य प्रशस्तपादभाष्यस्य पूर्वतनकथां किञ्चित् स्मृत्वा वयमग्रे गच्छामः। पूर्वं साधर्मवैधर्मप्रकरणे षण्णां साधर्म्यमुक्तं, पञ्चानाम् एवं त्रयाणाम्, अर्थात् द्रव्यगुणद्रव्यादीनां षण्णामपि साधर्म्यम् अस्तित्वं, भावत्वं, पदार्थत्वं, नियत्वम् इत्येवं रूपेण षण्णामपदार्थानाम् एकं साधर्म्यं पूर्वं प्रतिपादितं। तदनन्तरम् एवमेव पञ्चानां द्रव्यगुणकर्म सामान्यविशेषाणां पञ्चानां, तदनन्तरं च द्रव्यगुणकर्मणामेव त्रयाणां, गुणादिकमारभ्य पञ्चानाम्, एवं रूपेण साधर्मवैधर्मप्रकरणे साधर्म्यादिकं निरूपितं वर्तते। तत्र इदानीं यद्यपि त्रयाणाम् उक्तं, खलु द्रव्यगुणकर्मणां त्रयाणां तावत् एतावत्पर्यन्तम् उक्तं, द्रव्यं गुणः कर्म च इति त्रयाणां सत्ता सामान्यम् इत्येवं रूपेण नित्यद्रव्येभ्यः सर्वेषामपि द्रव्याश्रितत्वम् उक्तम्। नित्यद्रव्येभ्यः अन्यत्र नित्यद्रव्येभ्यः अर्थात् नित्यद्रव्याणि विहाय पृथिव्यादि चतुष्टयस्य परमाणवः, पृथिवी अप् तेजो वायुः आकाश वायुः इति पर्यन्तं चतुर्णां द्रव्याणां परमाणवः नित्यद्रव्याणि इत्युच्यन्ते। अन्यत् सर्वं कार्यद्रव्यम्, अर्थात् पृथिव्यादि कार्यं यद्वर्तते तत् अनित्यद्रव्यं, परमाणुः नित्यद्रव्यम्। एवं पृथिव्यादिचतुष्टयस्य ये परमाणवः ते नित्यद्रव्याणि। एवमेव आकाशादिपञ्चकम्, आकाशः, कालः, दिक्, आत्मा, मनः इति पञ्चद्रव्याणि नित्यद्रव्याणि एव, तेषां सृष्टिर्नास्ति। एतानि नित्यद्रव्याणि विहाय अन्येषां सर्वेषामपि द्रव्याश्रितत्वं सामान्यधर्मः। द्रव्याश्रित केषां पृथिव्यादि कार्यद्रव्यस्य, पृथिवी अप् तेजो वायुः इति चतुर्णां कार्यद्रव्यं यद्वर्तते तस्य, पुनः गुणः, अनित्यगुणाः, गुण कर्म सामान्य विशेष समवायः, सर्वेषामपि इतरपदार्थानां द्रव्याश्रितत्वं तु अस्त्येव। तस्मात् नित्यद्रव्याणि केवलं द्रव्ये आश्रितानि न भवन्ति, इतर सर्वं द्रव्याश्रितं भवति इति द्रव्याश्रितत्वं नित्यद्रव्येभ्यः अन्यत्र द्रव्याश्रितत्वं सामान्यधर्मः इत्युक्तम्। एतेन किं ज्ञायते? सर्वं द्रव्याश्रितं भवति, नित्यद्रव्यमात्रं द्रव्याश्रितं न भवति। किमर्थं? नित्यद्रव्यं तावत् न सृज्यते इत्यतः, तस्य उत्पत्तिर्न भवति इत्यतः, उत्पत्तिसद्भावे स्वोत्पत्तये किञ्चित् समवायिकारणम् अपेक्षितमित्यतः समवायिकारणरूपद्रव्ये आश्रितं भवति कार्यद्रव्यम्। उदाहरणं घटः। घटस्य अनित्यत्वात् स्वोत्पत्तये समवायिकारणम् अपेक्षते, तच्च समवायिकारणं तस्य अवयवः। एवञ्च अवयवरूपद्रव्ये घटः आश्रितः सन् उत्पद्यते इत्यतः द्रव्याश्रितत्वं तस्य अस्ति। एवं पटः तन्त्वाश्रितः सन् उत्पद्यते इत्यतः तस्य द्रव्याश्रितत्वम् अस्ति। परन्तु अनित्यद्रव्याणि विहाय सर्वाणि नित्यद्रव्याणि समवायिकारणं नापेक्षन्ते इत्यतः तेषां कुत्रापि आश्रितत्वं नास्ति। एवञ्च परमाणुः
अन्यद्रव्याश्रितं सत् अन्यद्रव्याश्रितः सन् न तिष्ठति। एवम् आकाशादिकमपि आकाशादिकं यद्यपि कुत्रापि द्रव्ये आश्रितं न भवति, आश्रितं सत् द्रव्यं न भवति, न भवति। किमर्थं? व्याप्तत्वात्, विभुत्वात्। विभुद्रव्यं कुत्रापि आश्रयं न प्राप्नोति, आश्रयमेव नापेक्षते, सर्वत्र व्याप्तत्वात्। सर्वत्र व्यापिनः पदार्थस्य आश्रयः किमर्थः? तस्मात् आश्रयाभावेपि आकाशादिकं तिष्ठति। यद्यपि सर्वे पदार्थाः कालमाश्रित्य तिष्ठन्ति, सर्वं कालाश्रितं भवति इति एकं वचनमस्ति। कालस्तावत् द्रव्यमेव, एवञ्च सर्वं कालाश्रितं भवति इति महाकाले सर्वस्य आश्रितत्वात् द्रव्याश्रितत्वं नास्ति इति कथम् उच्यते इति एकः प्रश्नः सम्भवति। एवञ्च नित्यद्रव्याण्यपि काले समाश्रयन्ते, परन्तु तत्र काले, महाकाले, अर्थात् कालिकसम्बन्धेन यः आश्रयः भवति, महाकालस्तावत् अन्येन सम्बन्धेन न, कालिकसम्बन्धेन आश्रयो भवति। अत्र नित्यद्रव्यातिरिक्तपदार्थानां द्रव्याश्रित्वं केन रूपेण उक्तं? कालिकसम्बन्धं विना, कालिकसम्बन्धातिरिक्त वृत्तिमत् सम्बन्धेन, अर्थात् आश्रितत्वम् इति कथनकाले वृत्तिनियामकसम्बन्धः कश्चित् अपेक्षितः। एवञ्च वृत्तिनियामकेन आश्रितत्वनियामकेन केनचित् सम्बन्धः, यथा संयोगसम्बन्धः उदाहरणं, वृत्तिनियामकसम्बन्धः इत्युच्यते। किमर्थं? संयोगेन अस्मिन् द्रव्ये इदम् आश्रितं भवति इति वक्तुं शक्यते। एवञ्च संयोगः वृत्तिनियामकः सम्बन्धः। एवमेव समवायः वृत्तिनियामकः, यतः समवायसम्बन्धेन एकं द्रव्यं द्रव्यान्तरे तिष्ठति। एवञ्च संयोगसमवायादिकम् अतिरिच्य कालिकसम्बन्धः वृत्तिनियामको न भवति। कालिकसम्बन्धेन महाकाले सर्वं वस्तु अस्ति इति सिद्धान्तः, परन्तु कालिकसम्बन्धः वृत्तिनियामकः इति वक्तुं न शक्यते। तस्मात् तत्र द्रव्याश्रितत्वं नायाति। तद्दृष्ट्या नित्यद्रव्येभ्यः अन्यत्र द्रव्याश्रितत्वम् इत्यत्र द्रव्य सर्वं कालाश्रितमस्ति इत्यतः स्वीकृत्य द्रव्याश्रितत्वम् आयातं नित्यद्रव्याणामपि इति न चिन्तनीयम् इति एकं समाधानम्। नित्यद्रव्याणि यद्यपि महाकाले सर्वाणि द्रव्याणि सन्ति, यथा कालसम्बन्धेन विना कः तिष्ठति? आत्मापि कालसम्बन्धेन तिष्ठति। तस्मात् सर्वेषां वस्तूनां कालसम्बन्धः जायते, परन्तु तद् कालसम्बन्धमात्रेण, महाकालसम्बन्धमात्रेण आश्रितत्वम् इति वक्तुं न शक्यते। तच्च महाकालाश्रितत्वं कालसम्बन्धमात्रं तत्, तत् आश्रयः इति वक्तुं न शक्यते। आश्रितत्वम् इति सर्वं कालाश्रितम् इति, कालस्तावत् सर्वाश्रयः इति इत्यस्य अर्थः कः इत्युक्ते अनित्यपदार्थाः ये भवन्ति ते कालाश्रिताः भवन्ति। नित्यपदार्थास्तावत् कालसम्बद्धाः भवन्ति। यथा कश्चित् पुरुषः कश्चित् पदार्थः उत्पन्नः, यथा अनित्यद्रव्यं, कस्मिन् काले उत्पन्नः इति प्रश्नः भवति। रामः अथवा कोऽपि पुरुषः, गान्धी महोदयः जीवति स्म, स्थितवान् कुत्र, कदा इति प्रश्नद्वयं भवति। देशप्रश्नः कुत्र इति, कदा इति कालप्रश्नः, एवञ्च कस्मिन् काले समाश्रितः सन् सः जीवति इति प्रश्नः। एवञ्च अनित्यवस्तूनां कालाश्रयस्तावत् स्पष्टं दृश्यते, स्पष्टम् अनुभूयते। तदभावे
अर्थात अनित्य पदार्थाः कालस्य अभावे कुत्रापि स्थातुं नैव शक्नुवन्ति, काले आश्रिताः एव भवन्ति। परन्तु नित्यवस्तूनां तथा आकाशः तिष्ठति इत्युक्ते कदा तिष्ठति इति कोऽपि न पृच्छति। आत्मा तिष्ठति, आत्मा वर्तते इत्युक्ते कदा वर्तते इति कोऽपि न पृच्छति। नित्यवस्तूनां कदा इति प्रश्नो न भवति, तस्मात् कालाश्रितत्वं तेषां नास्ति। अनित्यवस्तूनामेव वस्तुतः कालाश्रितत्वं। महाकालाश्रयः यः वर्तते भिन्नः, कालाश्रयः भिन्नः, महाकालाश्रयः भिन्नः। एवञ्च कालः द्विविधो भवति, महाकालः इत्येकः, खण्डकालः अपरः। एवञ्च उपाधिकारणेन यः खण्डकालः निष्पद्यते स च खण्डकालः एव अनित्यवस्तूनाम् आश्रयभूतः कालः। कालाश्रय सर्वाश्रय कालः इति महाकालः उच्यते, कालसम्बन्धमात्रं तत्। एवञ्च तेन व्यवहारोपयोगित्वं न भवति। महाकाले सर्वाश्रितमित्येतावता सर्वमाश्रितमित्येतावता तस्य कालव्यवहारे प्रयोजकत्वमे न भवति। कालः सर्वदा अस्ति, सर्वदा सर्वं तिष्ठति। किं तेन? तस्मात् रामः कदा आसीत्, कृष्णः कदा आसीत्, दुर्योधनः कदा आसीत्, गान्धी कदा अवर्तत इत्यादि प्रश्नानां समाधानाय यदुच्यते कालः उच्यते, अस्मिन् काले आसीत् इति, स च कालः न तु महाकालः, अपि तु खण्डकालः, सोपाधिकः खण्डकालः एव सः। एवञ्च अनित्यपदार्थाः खण्डकाले आश्रिताः भवन्ति, नित्यपदार्थास्तावत् खण्डकाले समाश्रिताः न भवन्ति। महाकाले आश्रयस्तावत् महाकाले सर्वेषां पदार्थानाम् आश्रयः इति कथनं तु केवलं कालसम्बन्धमात्रम् इति समाधानं, द्वितीयं समाधानम् इति शास्त्राणाम् अवलोकनेन यत् मया चिन्तितं तत्र भवतां पुरस्तात् उपस्थापितम्। एतत् अत्र ग्रन्थे कुत्रापि नोपलभ्यते, परन्तु एषः विषयः भवतां पुरस्तात् मया उपस्थापितः। इतः अनन्तरं सामान्यादीनां त्रयाणां स्वात्मसत्त्वं, बुद्धिलक्षणत्वम्, अकार्यत्वम्, अकारणत्वम्, असामान्यविशेषवत्वम्, नित्यत्वम्, अर्थशब्दानभिधेयत्वं च इति एते सामान्यधर्माः उक्ताः। किमेतत् बहु बहु सूक्ष्ममस्ति, अत्र बहवः विशेषाः अस्माभिः ज्ञातव्याः वर्तन्ते। सामान्यादित्रयाणां द्रव्यं गुणः कर्म इति लोके प्रसिद्धाः त्रयः अर्थाः ये सन्ति, लौकिकाः अर्थाः, तान् अर्थान् विहाय ये च शास्त्रीयाः अर्थाः, सामान्यं विशेषः समवायश्चेति शास्त्रकारेण निरुक्ताः अर्थाः, त्रयः अर्थाः सन्ति। एतेषां त्रयाणां सामान्यधर्मः इदानीम् उच्यते। स्वात्मसत्त्वम् अर्थात स्वात्मैव सत्त्वं, तस्य सत्त्वमिति पृथक् गुणो पृथक् धर्मो नास्ति। यत्र सत्त्वमिति पृथक् धर्मो नास्ति, अपि तु स्वात्मैव सत्त्वं भवति, अर्थात स्वरूपमात्रं सत्त्वं भवति। तदेव स्वरूपसत्त्वं यस्य भवति, अर्थात स्वरूपमेव सत्त्वं यस्य भवति, तत्तु सामान्यादित्रयाणां स्वरूपमात्रं सत्त्वं, तत् अतिरिक्तं सत्त्वं नास्ति। अर्थात एतेषां स्वरूपमात्रमेव सत्त्वं, द्रव्यगुणादीनां सत्त्वं तावत् अतिरिक्तो धर्मः। द्रव्ये सत्त्वं सामान्यरूपम्, अतिरिक्तं सः धर्मः द्रव्येषु आगन्तुकः। यथा घटः उत्पन्नः प्रथमक्षणे, उत्पन्नं द्रव्यं सत्त्वं स्वीकरोति, अर्थात सामान्य रूपं सत्त्वं प्राप्नोति, तदानीं सत्त्वं भवति। तत् गुणः उत्पन्नः, संयोगः उत्पन्नः, तर्हि संयोग उत्पत्तिकाले संयोगः सत्त्वं स्वीकरोति। तत् सामान्य रूपं सत्त्वं तत्र अर्थात सत्त्वं तावत् नित्यं, परन्तु सत्त्वसम्बन्धो जायते तस्य। सामान्य रूपस्य द्रव्यगुणातिरिक्तस्य कस्यचित् सत्त्वरूपस्य सामान्यस्य सम्बन्धः तस्मिन् द्रव्यादित्रये जायते। तादृशं सत्त्वं पुनः सामान्ये नाङ्गीक्रियते। तच्च स्वरूपमात्रं सत्त्वं यस्य भवति तत् सामान्यं विशेषः समवायः इति। अत्र किमर्थं सत्त्वादि सामान्यं नाङ्गीकृतम् इत्यत्र बाधकानि उच्यन्ते, कथयामि अहम् अनन्तरं।
एते पदार्थाः एकया दृष्ट्या एतेषां पदार्थरूपेण स्वीकृतिः शास्त्रे वर्तते. So they have ontological existence. परंतु तेषाम् एक्सिस्टेंस यदस्ति तत् सत्त्वसामान्यरूपेण गणयितुं न शक्यते. लोके तावत् द्रव्यगुणकर्माणि सन्ति इत्यस्य अर्थः तेषु सत्त्वरूपं सामान्यम् अस्ति इत्यर्थः. सामान्यम् अस्ति इत्यस्य सामान्ये सत्त्वम् अस्ति इति नार्थः, अपि तु सामान्यं सत्त्वस्वरूपम् इत्यर्थः. एवं विशेषः अपि सत्त्वस्वरूपम् इत्यर्थः. तत् स्वरूपमेव किञ्चित् अस्ति इत्यर्थः, ततोप्यधिक अतिरिक्तं सत्त्वं नास्ति इत्यर्थः. किमर्थमयं भेदः इत्युक्ते दिस् इस् लाजिकल कंस्ट्रक्शन. केवलं अतएव उक्तं बुद्धिलक्षणत्वम्. अत्र सामान्यादीनां त्रयाणाम् एवं द्रव्यादीनां त्रयाणां षट्सु पदार्थेषु द्रव्यगुणकर्माणि लौकिक अर्थाः सामान्य विषय समवायाः ते पदार्थाः. अर्थात् अर्थाः इति अर्थशब्दाभिधेयत्वं नास्ति इति अन्ते अन्ते उच्यते. पश्यन्तु अत्र अर्थशब्द अनभिधेयत्वम्. अर्थशब्देन सामान्य विषय समवायानां ग्रहणं नास्ति, अपि तु पदार्थशब्देनैव ग्रहणम् एतेषाम्. अर्थशब्देन ग्रहणं तावत् द्रव्यगुणकर्मणामेव. किमर्थम् एवं किमर्थं कृतम् इत्युक्ते बुद्धिलक्षणत्वम्. एतेषां स्वरूपं सत्त्वमिति एकमस्ति, तत् इतोपि स्पष्टं भविष्यति. बुद्धिलक्षणत्वं, बुद्धिरेव लक्षणं येषां तानि बुद्धिलक्षणानि भवन्ति. बुद्धिलक्षणत्वम् इत्यस्य अर्थः बुद्धिरेव प्रमाणम्. अन्येषामपि बुद्धिः प्रमाणं भवति. द्रव्यम् अस्ति इति बुद्धिः न भवति वा? परन्तु बुद्धिमात्रं यत्र भवति लक्षणम्, अन्यत् किमपि लक्षणं नास्ति. यथा द्रव्यमस्ति इति इत्यत्र प्रमाणं किमिति पृष्टे न केवलं बुद्धिमात्रं. मम भासते इत्यतः द्रव्यमस्ति इति नास्ति, अपि तु तस्य कार्याणि दृश्यन्ते. द्रव्यं कारणरूपेण कार्यरूपेण इव तस्य परिणामः दृश्यते. द्रव्यमस्ति चेत् घटः अस्ति चेत् जलानयनं भवति, क्रिया भवति. घटे रूपादिकमस्ति. एवं घटस्य कारणमपि अस्ति. एवं मृद् अस्ति चेत् मृदः घटः उत्पद्यते. सुवर्णलोहेन सुवर्ण आभरणानि निष्पद्यन्ते. एवञ्च आभरणेभ्यः सुवर्णस्य अस्तित्वं ज्ञायते. एवं रूपेण एतद् बुद्धिलक्षणं बुद्धिमात्रेण एतेषां ग्रहणं न भवति, अपि तु बुद्धिम् अनपहायापि एतेषाम् अस्तित्वं किञ्चित् लोके परिणामः दृश्यते. परन्तु एतेषां बुद्धिलक्षणं दिस् इस् लाजिकल कंस्ट्रक्शन इत्युच्यते खलु. एवं बुद्धिलक्षणम् इत्यस्य अर्थः दीस् आर् कान्सेप्ट्स् केवलं बुद्ध्या गृह्यन्ते, बुद्ध्या परिकल्पिताः, परिकल्पिताः पदार्थाः एते. अतएव बुद्धिलक्षणत्वम् इति शब्देन उक्तम्. एवं न गृह्यताम् एतत् भ्रान्तपदार्थः इति नास्ति तस्य अर्थः. प्रमेयाः एव एते. प्रमया एव गृहीताः इत्यतः एते प्रमेयाणि इत्येव उच्यन्ते. एतेषां वस्तुतः लोके स्वरूपतः सत्त्वम् अस्ति. प्रमेयरूपेण एव एतेषां ग्रहणमस्ति. को भेदः इत्युक्ते द्रव्यादित्रितयं लौकिकव्यवहारेषु उपयोक्तुं शक्यते. सामान्यादित्रितयं लौकिकव्यवहारेषु तेषां प्रयोगः नास्ति, अपि तु एतेषां कान्सेप्चुअली एतेषां शास्त्रविषय व्यवहारेषु एतेषां प्रयोगः. कान्सेप्चुअली एतेषाम् अभावे यदेव कान्सेप्ट् इति आङ्ग्लभाषायां यदुच्यते तद् बुद्धिलक्षणम् इति संस्कृतव्यवहारः, शास्त्रीयव्यवहारः बुद्धिलक्षणम्. सो दिस् इस् कान्सेप्ट्. कान्सेप्ट् इत्युक्ते यथा डेमोक्रेसी इस् एन् ऐडिया. डेमोक्रेसी अस्ति वा? अस्ति, लोके अस्ति. डेमोक्रेसी कारणतः एव लोके व्यवहारः. परन्तु डेमोक्रेसी कुत्रापि द्रव्यवत् दर्शयितुं न शक्यते. डेमोक्रेसी इत्यस्य द्रव्यवत् लोके तस्य परिणामादिकं दर्शयितुं न शक्यते. इट् इस् ए कान्सेप्ट्. तस्मात् बुद्धिलक्षणम् इति शब्दस्य अर्थः कान्सेप्ट् इति यदुच्यते तत् बुद्धिलक्षणशब्देन अत्र उच्यते. अतः सामान्यादित्रयं सामान्यविषय शास्त्रीयाः पदार्थाः एते बुद्धिलक्षणाः पदार्थाः.
अतएव अग्रे उक्तम् अकार्यत्वम् एतेषाम् अन्यकार्यत्वं नास्ति अन्यस्य कस्माचिदपि पदार्थात् निष्पन्नम् इति नास्ति एतत् कार्यं न भवति द्रव्यं सामान्यं विशेषः समवायः इति त्रयमपि नित्यत्वात् अन्यस्य कार्यं नास्ति अन्यस्य अन्यस्य कृते कारणं भवति वा इत्युक्ते कारणमपि न भवति अकारणत्वं कस्यापि कारणं न भवति अतएव कारणत्वं च अन्यत्र पारमाण्डल्यादिभ्यः इत्यत्र एतेषां कारणत्वं नाङ्गीकृतम् अकारणत्वम् असामान्य विशेषवत्वं सामान्ये सामान्यं पुनः नाङ्गीक्रियते विशेषेपि नाङ्गीक्रियते विशेषेपि सामान्यमपि नाङ्गीक्रियते विशेषोपि नाङ्गीक्रियते समवायः एकत्वात् सामान्यमपि नास्ति विशेषोपि नास्ति एवञ्च सामान्य विशेष अभावः कुत्र अस्ति सामान्य विशेष समवायेषु अस्ति नित्यत्वम् अर्थात् स्पष्टमुक्तम् अत्र नित्यत्वं नित्यं नित्यपदार्थाः एतेषां नाशेव नास्ति तस्मात् अन्ते अन्ततो गत्वा उक्तम् अर्थशब्द अनभिधेयत्वम् अर्थशब्दः इत्युक्ते लौकिकार्थे एव अर्थशब्दप्रयोगः सामान्याः लौकिकाः यं पदार्थं प्रतीयन्ते यं पदार्थं गृह्णन्ति स एव अर्थः लोके अर्थः इत्युच्यते तस्य किमपि प्रयोजनं लौकिकं प्रयोजनं भवति तत् एतत् लौकिकं प्रयोजनं नास्ति एतत् शास्त्रव्यवहारार्थम् एतत् सर्वं स्वीकृतं सामान्यमिति किमर्थं स्वीक्रियते व्यवहारव्यवस्थायै एवमेव विशेषः किमर्थम् इत्युक्ते भेदकधर्मः कश्चिदपेक्षितः तत् एतत् केवलं कान्सेप्चुवल् जस्टिफिकेशन् भेदः किमर्थः लोकपदार्थेषु तत्र एतदर्थं भेदः इति भेदः दर्शितः विशेषः एवञ्च एवं रूपेण अर्थशब्दानभिधेयत्वमपि एतेषां पदार्थानां वर्तते अर्थात जातौ जातिर्नास्ति असामान्य विशेषाभावः अनन्तरं एवञ्च एतत् अर्थः इति कुत्रचित् सामान्य विषय समवाय अर्थः इति कुत्रचित् व्यवहारः अस्ति चेत् प्रणादर्शने तत्र द्रव्य गुण कर्म कर्मसु एव सः व्यवहारः न तु अन्य पदार्थेषु तस्य व्यवहारो नास्ति पृथिव्यादीनां नवा इतः परं पृथिव्यादीनां नवानां द्रव्यत्वयोगः एवं पृथिव्यादीनां नवानां साधर्म विषये चिंता जाता अर्थात एतावत्पर्यन्तं पदार्थ सामान्य विषये साधर्म वैधर्म विचारः प्रवृत्तः पदार्थ सामान्य विषये साधर्म वैधर्म विचारात् परं वयं यदि सूत्राणि पश्यामश्चेत् एतावत्पर्यन्तं सूत्राणां दृष्ट्वा वयम् अग्रे गच्छामः एतत् पूर्वं दृष्टम् अस्माभिः द्रव्यगुणयोः सजातीय आरम्भकत्वं साधर्म्यम् अर्थात द्रव्यस्य गुणस्य च सजातीय वस्तुआरम्भकत्वमेव अस्ति विजातीयं वस्तु तथा पृथिव्येव उत्पद्यते रूपेण रूपमेव अर्थात एकं रूपम् अवयवगतं रूपम् अवयविनी सजातीयं रूपं जनयति न तु विजातीयम् एवं संयोगः संयोगान्तरं जनयति न तु विजातीयम् एवञ्च द्रव्यगुणयोः सजातीय आरम्भकत्वं लोके दृष्टं तदपि स्वीकृतम् द्रव्याणि द्रव्यान्तरम् आरभन्ते गुणश्च गुणाश्च गुणान्तरम् कर्म कर्म साध्यं न विद्यते एवञ्च एतत् अयमपि विशेषः अत्र उक्तः कर्म कर्माणि कुतो न कर्मान्तरम् आरभन्ते इत्यतः कर्माणि कर्म साध्यं न विद्यते
एवञ्च अत्र कर्माणि कर्मान्तरं किमर्थं न जनयति एकं कर्म कर्मान्तरं किमर्थं न जनयति कर्म इत्युक्ते अत्र कर्मणः फलम् इति यथा प्रारब्धकर्म तादृश अर्थः नास्ति क्रिया इत्येव अर्थः कर्म इत्यस्य केवलं क्रिया अर्थात् एक क्रिया भवति चेत् हस्ते क्रिया जाता अधुना गतिरूपक्रिया उत्पन्ना तर्हि पूर्वकर्मणा पूर्वक्रिया उत्तरक्रिया न जायते अपि तु पूर्वक्रिया उत्तरदेश संयोगः जायते पूर्व विभागः जायते पूर्वदेश विभागो जायते तावदेव एवञ्च गुणजननं शक्तिः कर्मणे वर्तते तदनन्तरम् एवञ्च द्रव्ये क्रिया जायते सा च क्रिया केन जायते इत्युक्ते सा च क्रिया अन्यस्य तत्र द्रव्यं तु कारणमस्ति एव द्रव्यं तु कारणं भवति कर्मान्तरं तत्र कारणं नास्ति कर्मारम्भकं न भवति अन्यत् क्रिया न जनयति अपि तु जनकं किम् इत्युक्ते कर्म संयोगं वा विभागं वा जनयति तेन संयोगेन विभागेन वा क्रियान्तरं जायते न तु साक्षात् क्रिया क्रियान्तरम् एवञ्च सर्वत्रापि क्रिया क्रियान्तरारम्भकं न भवति अपि तु गुणः एव क्रियान्तरारम्भकं भवति आरम्भकः भवति इति कश्चन सिद्धान्तः एतत् किमर्थम् उक्तम् इति मयापि विचारः कृतः अत्र एवं भाति दीस् आर् जस्ट् एक्सियम्स् केषुचित् विषयेषु मूलभूतसिद्धान्ताः केचन भवन्ति यथा उदाहरणम् उत्पन्नं द्रव्यं प्रथमक्षणे अगुणं निष्क्रियं च तिष्ठति इति वैशेषिकाणां सिद्धान्तः तत्र अस्ति किञ्चित् तर्कः कश्चिदस्ति यदा प्रथमक्षणे द्रव्यं जायते उत्पद्यते अर्थात् उदाहरणं तन्तुषु पटः उत्पन्नः यदा उत्पन्नः तन्तुषु पटः यदा उत्पन्नः उत्पन्ने पटे प्रथमक्षणे रूपम् अथवा अन्य क्रिया वा नास्ति रूपादि गुणो नास्ति चलनादि क्रिया नास्ति किमर्थमिति यावत्पर्यन्तं द्रव्यमेव नास्ति तत्र रूपं गुणो वा कथं रूपम् अथवा क्रिया वा कथम् उत्पद्यते द्वितीयक्षणे पूर्वक्षणे द्रव्यस्य सद्भावात् द्वितीयक्षणे तत्र नीलरूपं वा पीतरूपं वा यथा कारणं तत्र उत्पद्यते एवमेव क्रिया अपि उत्पद्यते एवञ्च क्रियायाः गुणस्य वा उत्पादनार्थं समवायकारणं यदस्ति प्रथमक्षणे यदा उत्पद्यते तदनन्तरमेव द्वितीयक्षणे गुणक्रियादिकं जायते इत्यतः प्रथमक्षणे द्रव्यं निरूपं निष्क्रियं च तिष्ठति इति नियमः दिस् इस् एक्सियम् एतदर्थं भवद्भिः कष्टं किमपि अन्यत् न चिन्तनीयम् एवमेव एकं द्रव्यं सजातीयद्रव्यान्तरं जनयति किमर्थं विजातीयं न जनयति तेषां सिद्धान्ते नाङ्गीकारः यथा साङ्ख्यानां सिद्धान्ते पञ्चभूतानि मिलित्वा पाञ्चभौतिकं वस्तु निष्पादयति पञ्चभूतानि तत्र सम्मिश्रितानि भवन्ति पाञ्चभौतिकम् एकं द्रव्यं सिद्ध्यति तथा नैयायिकेषु अङ्गीकृतं पृथिव्या पृथिवीद्रव्यं जलेन जलीयं द्रव्यम् एवं रीत्या पृथिव्यादिभूतचतुष्टयेन पृथिव्यादिभूतचतुष्टयं पृथगेव द्रव्यं जायते द्रव्यं सजातीयं द्रव्यमेव जनयति अतः पाञ्चभौतिकं किमपि नास्ति एवम् एतत् शरीरमपि एकजातीयं भवति नानाजातीयपदार्थाः एकत्र मिश्रिताः भवन्ति इति नाङ्गीक्रियते तस्मादेव कारणेन गुणः गुणान्तरं जनयति इति सः सजातीयमेव जनयति इति स्वीकृतम् कर्मणि केवलं कर्म कर्मान्तरं न जनयति अपि तु गुणो वा अन्यद्वा किञ्चित् क्रियां जनयति क्रिया तावत् गुणं वा द्रव्यं वा जनयति परन्तु क्रियां न जनयति एवञ्च क्रियायाः क्रियान्तरजनकत्वं नाङ्गीकृतं परन्तु वेगादिजनकत्वं स्वीकृतं विभागादिजनकत्वं स्वीकृतं संयोगादिजनकत्वं स्वीकृतं क्रिया तावत्
क्रियान्तरं न जनयति। एवञ्च एवं रीत्या कश्चन मूलभूतसिद्धान्तः स्वीकृतः, स च सिद्धान्तः अत्र वर्णितो वर्तते। एवमेव द्रव्यं न द्रव्यं कार्यं कारणं च वदति। नाशयति इत्यर्थः। द्रव्यं कार्यं कारणं च न वदति। न वदति इत्युक्ते न हन्ति इत्यर्थः, न नाशयति इत्यर्थः। वदति इति कथं प्रयोगः? एषः आर्षः प्रयोगः, आर्षः सौत्रः प्रयोगः इत्युच्यते। सूत्रकारस्तावत् वदति इति प्रयोगं कर्तुं शक्नोति। तस्य वदति इति यद्यपि लोकेषु तथा प्रयोगः नास्ति, वदति इति प्रयोगः नास्ति, सौत्रः निर्देशः। हन्ति इत्यर्थः, नाशयति इत्यर्थः। द्रव्यं कार्यं कारणं च न वदति। गुणकर्माभ्यां द्रव्यस्य वैधर्म्यं किमस्ति इत्युक्ते एतत् स्वकार्यं स्वकारणं वा न हन्ति। द्रव्यं न स्वकार्यं हन्ति न वा स्वकारणं हन्ति। कार्यकारणभावोत्पन्नयोः द्रव्ययोः मध्यपातकभावो नास्ति इत्यर्थः। अर्थात् तन्तुः पटम् उत्पादयति चेत् पटः तन्तुं नाशयितुं न शक्नोति, स्वनाशकं भवति खलु। अन्यथा तन्तुमेव कथं नाशयति? एवञ्च स्वकारणं नाशयित्वा द्रव्यम् उत्पादयितुं न शक्नोति, उत्पत्तुं न शक्नोति। अत एव तन्तुं वा तन्तुः पटं वा न नाशयति, तन्तुः पटं वा पटः तन्तुं वा न नाशयति। कार्यरूपं वा कारणरूपं वा द्रव्यम् एकं द्रव्यं द्रव्यान्तरं न नाशयति। परन्तु एकं द्रव्यं द्रव्यान्तरं नाशयितुं शक्नोति। यथा घटं मुद्गरः नाशयति, मुद्गरप्रहारेण घटः नष्टः। तदानीं मुद्गरः द्रव्यान्तरं, घटः तस्य कार्यं वापि नास्ति कारणं वापि नास्ति, कार्यकारणम् उभयमपि न भवति। तादृशं घटं मुद्गरः नाशयति। एवञ्च द्रव्यं द्रव्यान्तरं नाशयति, परन्तु तत् कारणं वा कार्यं वा न भवेत्। यदि कार्यं वा कारणं वा भवति तर्हि स्वजनकभूतं द्रव्यं स्वजन्यं स्वकार्यभूतं वा द्रव्यं न नाशयति इति नियमः। अन्यथा पटः उत्पन्नस्य तन्तुः किमर्थं नष्टः इति तन्तुः नष्टश्चेत् पटोपि नष्टो भवति। अतः पटः तन्तुं न नाशयति। तन्तुः पटं किमर्थं न नाशयति इति चेत् किमर्थं न नाशयति इत्युक्ते स्वजनितं पटं यदि नाशयति तर्हि कदापि पटः नोत्पन्नः स्यात्। अत एव एतद्द्वयम् एषः नियमः। पट परस्पर द्रव्यं द्रव्यान्तरं यद्यपि नाशयति, परन्तु कार्यकारणभावापन्नयोः द्रव्योर्मध्ये मध्यघातकभावो नास्ति इति नियमः स्वीकृतः। एवञ्च दीस् आर् एक्स्ट्रार्डिनरी नियमाः। एतत् सर्वम् अहम् एक्सियम्स् इति कथयामि। अर्थात् एते स्वतः सिद्ध नियमाः, एक्सियम् इत्यस्य अनुवादः स्वतः सिद्ध नियमाः अथवा स्वतः सिद्ध न्यायाः, स्वतः सिद्ध न्यायाः भवन्ति। अतएव न्यायनयः इत्युच्यते खलु, नैयायिकानां नयः। एतत् काणादनयः। काणादनयः स्वसिद्धनयः कः इत्युक्ते द्रव्यं द्रव्यान्तरं कार्यकारणभावापन्नयोः द्रव्योः परस्परमध्यघातकभावो नास्ति। प्रथमक्षणे द्रव्यं निर्गुणं निष्क्रियं च तिष्ठति। एवं कर्म कर्मान्तरं नारभते, गुणः गुणान्तरमारभते सजातीयमेव, द्रव्यं द्रव्यान्तरमारभते सजातीयमेव। एवं रूपेण एते कणादनयाः सिद्धाः नयाः भवन्ति। तादृशाः नयाः अत्र एक्सियमेटिक् सेटअप एतदेव एक्सियम्स् एव उच्यन्ते। ततः परं तत् लाजिकली यू कैन कंस्ट्रक्ट द होल शास्त्र। एकवारं मूलभूतनयाः उच्यन्ते, नियमाः उच्यन्ते, तादृश नियमाश्रयेण समग्र सिद्धान्तः अस्माभिः इदानीं स्वयमेव स्थापयितुं शक्यते। गुणास्तावत् उभयवध्याः इति। उभयथा गुणाः इत्युक्ते उभयवध्याः इत्यर्थः। उभयथा कार्यवध्याः कारणवध्याश्च।
गुणास्तावत् कार्येण कारणेन उभयथापि तेषां वधो जायते नाशो जायते तथा कश्चित् गुणः स्वकार्येणापि नश्यति स्वकारणेनापि नश्यति यथा शब्दं स्वीकुर्वन्तु एवं शब्दः क्रमशः उत्पद्यते शब्देन शब्दो जायते तेन शब्देन शब्दान्तरं जायते तेन शब्देन शब्दान्तरं जायते अतः मम मम मुखात् निष्पन्नः शब्दः साक्षात् भवतां कर्णपटलं न प्रविशति अपि तु मम मुखात् निर्गतः शब्दः अत्र शब्दान्तरं जनयति अत्र शब्दान्तरं जनयति अत्र शब्दान्तरं जनयति पुनः सङ्गणकयन्त्रे गत्वा पुनः शब्दान्तरं जनयति सशब्दः भवतां यन्त्रं प्रविश्य शब्दान्तरं जनयति सश शब्दः दशवारं शब्दान्तरं जनयित्वा भवतां कर्णपटलं प्रविशति एवञ्च अत्र मध्ये बहवः शब्दाः सन्ति तरङ्गवत् बहवः शब्दाः सन्ति अथ वेव्स् इत्युच्यन्ते आधुनिककाले बहवः शब्दाः सन्ति परन्तु एकः शब्दः शब्दान्तरं जनयति पूर्वशब्दं नाशयति स च शब्दः शब्दान्तरं जनयति पूर्वशब्दं नाशयति एवं एवं रीत्या क्रमशः शब्दानां पूर्वनाशकत्वं वर्तते एवञ्च एते कार्येण वध्याः भवन्ति अन्त्यशब्देन कारणे नाशः तत्र कार्यं नास्ति खलु तस्य अन्त्यशब्दस्य कारणमेव अस्ति कार्यं नास्ति खलु अतः कारणवध्यः भवति सः एवञ्च गुणाः कार्येण कारणेन वा नष्टा भवन्ति इति उभयथा गुणाः इत्युक्तम् कार्यविरोधि कर्म कार्यं विरोधि यस्य यस्य कर्मणः कार्यं विरोधी भवति सः तत्कर्म कार्यविरोधी भवति कर्म कदा नश्यति इत्युक्ते स्वकार्येण नश्यति अर्थात यावत्पर्यन्तं कर्मणः फलं न जायते तावत्पर्यन्तं कर्म कर्म गच्छति यथा गतिरूपक्रिया तावत् उत्तरदेशसंयोगपर्यन्तं भवति उत्तरदेशसंयोगः जातश्चेत् तदानीं संयोगेन क्रिया नश्यति एवञ्च फलेनैव क्रियायाः नाशः यत् जन्यः यः गुणः तेनैव क्रियायाः नाशः एवञ्च क्रियायाः नाशः स्वकार्येणैव यदि कार्यं सम्पादयति चेत् क्रिया नष्टा भवति अतएव खलु यावत्पर्यन्तं कार्यं न जायते तावत्पर्यन्तम् अस्माभिः क्रिया क्रियते यदा च अभीप्सितं कार्यं जातं फलं जातं झटिति क्रिया नश्यति अतएव कार्यविरोधी कर्म इत्युक्तम् एवञ्च कर्मणः नाशकं स्वकार्यमेव भवति इत्यर्थः द्रव्यलक्षणं किमस्ति इत्युक्ते क्रियागुणवत् समवाये कारणम् इति द्रव्यम् क्रियागुणवत् क्रियावत् गुणवच्च क्रियावत् द्रव्यमेव भवति क्रिया क्रियान्तरे नास्ति गुणान्तरे नास्ति कुत्रापि अन्यत्र नास्ति तस्मात् क्रियावत् गुणवत् समवायिकारणं च सर्वेषां द्रव्यमेव अन्यत् किमपि समवायिकारणं न भवति तस्मात् समवायिकारणम् इति साधर्म्यं क्रियावदिति साधर्म्यं गुणवदिति साधर्म्यं द्रव्याणामेव तस्मात् एतद् द्रव्यलक्षणम् इत्युक्तम् सो एतदपि एक पश्यन्तु दिस् इस् एक्सियोमेटिक् एक्स्प्रेशन् इति समवायिकारणं द्रव्यमात्रम् इति उक्तम् अन्यत् सर्वं समवायिकारणं न भवति तथा अन्यत्र कुत्रापि समवायिकारणं मार्गणमेव भवद्भिः न करणीयम् एवञ्च अन्यत् यत्किमपि उत्पद्यते तस्य समवायिकारणम् इत्युक्ते द्रव्यमेव चिन्तनीयं भवद्भिः गुणो वा क्रिया वा विशेषो वा समवायिकारणं न भवति सो समवायिकारणम् एकमेव द्रव्यमात्रम् तस्मात् एतादृशानि लक्षणानि कणादसिद्धान्तस्य निरूपणाय स्वतःसिद्धः नयाः भवन्ति स्वतःसिद्धनयाः एक्सियम्स् भवन्ति तदेव सूत्ररूपेण शास्त्रकारेण एतत् सर्वं लिखितं वस्तुतः शास्त्राणि कथं लिख्यन्ते इत्युक्ते लक्षणमुखानि भवन्ति शास्त्राणि फस्ट् यू डिफाइन् युवर् एक्सियम्स् अनन्तरं प्रक्रियां कथयन्तु सर्वं स्वयमेव सिद्ध्यति यद् मैथमेटिकल मॉडल उच्यते गणितशास्त्रस्य मॉडल
डिफाइन and then define operations. तदनन्तरं सर्वं सिद्धं, गणितम् अन्यत् किमपि नास्ति। एवमेव अत्रापि एतेषु शास्त्रेषु मूलभूताः सिद्धान्ताः अत्र निरूपिताः, सिद्धान्तसिद्धनयाः निरूपिताः, स्वतःसिद्धनयाः निरूपिताः। एतेषाम् आधारेण सर्वग्रसिद्धान्तः अत्र निरूप्यते। एवञ्च एतावत् अत्र सूत्राणां पठनम् अद्य अलम्। अद्य वस्तुतः तत्र केचन प्रश्नाः अत्र बहुभिः पृष्टाः सन्ति। तत्र विशिष्य एकं मेल् रूपेण, मेल् द्वारा मम प्रश्नः समागतः वर्तते डॉक्टर धवल पटेल महोदयस्य। अतः अहं तत् चर्चयितुमेव इच्छामि, यतः तत् कश्चन भागः मया नावगतः, अतः चर्चां कृत्वा निर्णयं करिष्यामि। अत्र कश्चन प्रश्नः पृष्टः अस्ति, अवयवावयविनोः समवायसम्बन्धः गुणगुणिनोः समवायसम्बन्धौ समानौ वा भिन्नौ वा? समीचीनः प्रश्नः, वेरी गुड क्वेश्चन। यद्यपि समवायः इति एक एव, समवायः भिन्न भिन्न नाना समवायाः नाङ्गीकृताः। यतः बुद्धिलक्षणः अयं पदार्थः, अयम् अर्थो नास्ति। यदि अर्थश्चेत् लोके यावन्तः प्रतीतयः तावन्तः अर्थाः। पश्यन्तु, अयं भेदः। अहं मम गृहे अहं येन पानपात्रेण जलं पिबामि, भवतां गृहेपि तेनैव पानपात्रेण जलं भवन्तः न पिबन्ति। तत् पानपात्रं भिन्नं, मम गृहे विद्यमानं भिन्नं, मया गृह्यमाणं जलं, मया पीयमानं जलं भिन्नं, भवता पीयमानं जलं भिन्नं, एषः अर्थः। परन्तु कान्सेप्चुअली मम हस्ते विद्यमानस्य पदार्थस्य एवं तद्गुणानां च मध्ये विद्यमानः सम्बन्धः, भवतां गृहे विद्यमान पदार्थस्य तत्र गुणानां च विद्यमाने मध्ये विद्यमानः सम्बन्धः भिन्नः किमर्थं स्यात् इति प्रश्नः। दिस् ओन्ली कान्सेप्ट। किमर्थं? स च वस्तुतः तस्य गुणः द्रव्यम् इत्येव अस्ति, परन्तु गुणद्रव्ययोः किमर्थं पृथक् सिद्धिर्नास्ति इति चेत् तत्र अपृथक् सिद्ध संबंध रूपेण प्रामाणिकतया कल्पितः बुद्धिलक्षणः, बुद्धिलक्षण इत्येव उक्तमस्ति, बुद्ध्या कथं विवेक्तुं शक्यते इति बुद्ध्या विवेचनाय बुद्धिलक्षणः कश्चन संबन्धः कल्पितः। कल्पितः इत्यस्य अर्थः केवलं कल्पना मात्रं न, स बुद्धिलक्षणः इत्येव उक्तं। बुद्ध्या सह अस्माभिः प्रकल्पितः, तन्नास्ति चेत् पृथक् सिद्धिर् किमर्थं नास्ति इति उत्तरं दातुं नैव शक्यते। तस्मात् तत्र प्रमेयरूपेण तत्तत् पदार्थेषु तादृशस्य समवायस्य एकस्यैव कल्पना अस्माभिः क्रियते, पृथक् पृथक् समवायानां कल्पना न क्रियते। तस्य अर्थत्वाभावात् सः अर्थः नास्ति, सः बुद्धिलक्षणः पदार्थः। So this is logical construction. Logically यत् construction कृतं तस्य अस्माभिः पृथक् पृथक् किमर्थं स्वीकरणीयम्? एक एव अलम् इति दृष्ट्या सूत्रकारेण एक एव समवायः कल्पितः। तर्हि परन्तु एषः प्रश्नः बहु सम्यक् अस्ति, परन्तु अवयवयोर्मध्ये गुणगुणिनोर्मध्ये यः समवायसम्बन्धः वास्तविकः अस्माभिः कल्पितोऽपि अनुभूयते, स च एकप्रकारको न भवितुम् अर्हति। यतः तत्र प्रतियोगिनोः भिन्नत्वात् तेषां स्वभावानुगुण्येन तत्र समवायस्य ईषत् स्वरूपभेदः अस्माकं मनसि आगच्छति खलु इति प्रश्नः। यथा तत् वस्तूनां स्वभावः भिन्नः अस्ति, अवयविनोः स्वभावः भिन्नः, गुणगुणिनोः स्वभावः भिन्नः, तदनुगुणं समवायः तत्र व्यवस्थापितः वर्तते खलु इति प्रश्नः। बहु समीचीनः प्रश्नः। तादृशं भिन्नत्वं वस्तुतः
किमर्थं तादृशं भिन्नत्वम् अनुभूयते? एकस्यैव समवायस्य प्रतियोगिभेदेन तादृशभेदः दृश्यते। कदाचित् लोके एतादृशं भवति। एकस्यैव सूर्यकिरणस्य स्थानभेदेन रूपान्तरं दृश्यते। एकस्यैव पदार्थस्य स्थानभेदेन परिणामभेदः दृश्यते। एवमेव एकस्यैव समवायस्य प्रतियोगिभेदेन, प्रतियोगिनो भिन्नौ, तेन कारणेन तस्य स्वभावः भिन्नः न जातः, अपि तु तस्य भिन्नत्वम् अस्माभिः अनुभूयते पार्श्वस्थ प्रतियोगिभेदेन। एवं रूपेण अस्माभिः सूत्रकारस्य अभिप्रायः चिन्तनीयः। अतः भेदः प्रतियोगिभेदकारणतः एकत्वं तावत् बुद्धिलक्षणत्वात्, तस्य पदार्थस्य बुद्धिलक्षणत्वात् एकत्वं, प्रतियोगिभेदेन भिन्नत्वम्। एवञ्च अतएव सप्रतियोगिकानाम् एतेषां प्रतियोगिभेदेन भिन्नत्वम् एव भवति इति सूत्रकारेणापि अङ्गीकृतं, शास्त्रकारैः तत्तत् स्थानेषु वर्णितमपि प्रतियोगिभेदेन। परन्तु प्रतियोगिः भिन्नः, वस्तुतः समवायः भिन्नो नास्ति इत्यर्थः। अन्यदपि समाधानं, यद्यपि एतत् समाधानं शास्त्रसूत्रकारमतं गृहीत्वा, परन्तु रघुनाथशिरोमणिना पदार्थपरीक्षा स्वग्रन्थे क्रियते। अर्थात् एतेषां सर्वेषां पदार्थानां परीक्षा कृता वर्तते। वस्तुतः समवायः भिन्नः भिन्नः अपि एक एव अपेक्षितो वा, अखण्डः एकः समवायः नित्यसमवायः अङ्गीकर्तव्यो वा नास्ति। समवायाः भिन्नाः अपि भवितुम् अर्हन्ति। तत्तत्स्थाने भिन्नानां समवायानाम् अङ्गीकारे इत्यं रूपेण एतेषां सर्वेषां पदार्थानां भेदः तावत् अङ्गीकर्तव्यः एव इति समवायस्यापि नानात्वं, समवायस्य अनित्यत्वं स्वीकृतमेव तेन। एवं नव्यनैयायिकानाम् एकया दृष्ट्या रघुनाथशिरोमणीत्यादीनां पदार्थतत्त्वविवेचनम् इत्यादि ग्रन्थेषु वयं पश्यामश्चेत् समवायनानात्वङ्गीकारे क्लेशेव नास्ति। अतः एतदेकं समाधानं भवति। परन्तु पूर्वम् अन्यः प्रश्नः स्वीकृतः। तन्तुपटयोः कपालघटयोः अन्योन्यघातकत्वनिवारणं बुद्धिमारोहति, परन्तु दध्युत्पत्त्यनन्तरं दध्नः क्षीरनाशघातकत्वं कथं न सिद्ध्यते वैशेषिकैः? सम्यक्। एवं दधि यदा उत्पन्नं क्षीरं नष्टं खलु इति प्रश्नः। परन्तु दधि एव अङ्गीक्रियते, परन्तु तत्र पीलुपाकवादो वा पिठरपाकवादो वा स्वीक्रियते चेदपि उभय प्रकारद्वयं तैः स्वीकृतं। कथं दधि उत्पद्यते इत्युक्ते पीलुपर्यन्तं परमाणुपर्यन्तमपि क्षीरस्य नाशे सति तदनन्तरं द्रव्यान्तरस्य दध्नः आरम्भः इति। एवञ्च पीलुपाकवादमते क्रिया अर्थात् पाकेन तत्र संयोगः जायते, अग्निसंयोगः जायते। अग्निसंयोगवशात् द्रव्यं सर्वथा नश्यति, तस्य नाशात् परं पुनः दधिरूपेण तस्य उत्पत्तिः जायते इत्यङ्गीकारे पाकवादे सर्वथा वस्तुतः दध्नः क्षीरनाशकत्वं नास्ति, अपि तु संयोगस्यैव पाकस्यैव क्षीरनाशकत्वं, तदनन्तरं दध् उत्पादकत्वं च। तस्मात् दधि क्षीरयोः परस्परं वध्यघातकभावः नास्ति।
पुनश्च यदि पिठरपाकवादः स्वीक्रियते साक्षात् क्षीरे एव सर्वगुणाः नष्टाः गुणान्तराणि उत्पद्यन्ते पाकेन इति चेदपि तस्मिन् पक्षेपि क्षीरस्य दध्नः क्षीरघातकत्वं नास्ति। किमर्थं? केवलं गुणाः नष्टाः, द्रव्यं तदेव। तस्मिन्नेव द्रव्ये गुणान्तरमात्रम् आगतं, तस्मात् क्षीरनामपरिवर्तनं जातं दधि इति तावता गुणभेद एव जातः, गुणनाशकत्वमेव आगतं, न तु द्रव्यस्य। द्रव्यं न नष्टमेव। इत्येवं रूपेण उभयथापि क्षीरदध्नोः वध्यपातकभावो नास्ति इत्येव समाधानम्। प्रथमप्रश्नस्य द्वितीयप्रश्नस्य च एवं रूपेण उत्तरं चिन्तनीयमिति भाति। परन्तु तत्र भवान् अत्र यदि अस्ति तर्हि योऽयं प्रश्नः पूर्वं भवता कृतः तस्य प्रश्नस्य वयं अहं किञ्चित् अवगन्तुम् इच्छामि। सः तस्य प्रश्नस्य को अभिप्रायः इति वैशेषिकदर्शनप्रश्नाः इति अत्र अहम् उद्घाटयामि। यथा किरणावलीं गृहीत्वा अत्र कश्चन प्रश्नः उत्पादितः। उपप्लवावस्थायां तन्निमित्तमिति चेत् न अनुपप्लवस्यापि तत्साध्यत्वात्। तच्छब्द यथा प्रकरणम् अहं न जानामि इत्यतः पूर्णं प्रकरणं यदि मम पुरस्तात् स्यात् तर्हि तच्छब्देन किं ग्राह्यमिति अहं कर्तुं शक्नोमि। अहं किरणावली ग्रन्थं भवान् पूर्णं प्रेषयति चेत् अहं तत् द्रष्टुं शक्नोमि। द्वितीयोद्धरणस्य स्वप्रकाशसुखात्मकस्य ब्रह्मणः नित्यतया मुक्तसंसारिणः अविशेषापातात् पुरुषप्रयत्नं विनापि तत्सत्त्वेन तस्य अपुरुषार्थत्वात्। स्वप्रकाशसुखात्मकस्य ब्रह्मणः नित्यत्वात्। यतः ब्रह्मणः नित्यत्वं तावत् स्वीकृतं, स्वप्रकाश सुखरूपत्वं स्वीकृतं। सः मुक्तसंसारिणः अविशेषापातात्। यद्यपि अहं प्रकरणम् इच्छामि, प्रकरणेन तत्र अविशेषापातात् इत्यस्य अर्थः तयोः कोऽपि विशेषो नास्ति। तस्मात् तयोः ब्रह्मणः वा अविशेषापातात् शब्दस्य अर्थः पृष्टश्चेत् ब्रह्मणः मुक्तसंसारिणश्च मध्ये कोऽपि विशेषः वक्तुं न शक्यते इत्यतः अविशेष आपादनात्, अविशेषः अस्ति इत्यर्थः अविशेष आपादनात् केनापि निमित्तेन अविशेषः संभवति, आपाद्यते, तेन कारणेन पुरुषप्रयत्नं विनापि तत्सत्त्वेन सुखसत्त्वेन तस्य अपुरुषार्थत्वात्, सुखस्य अपुरुषार्थत्व प्रसङ्गः इति प्रसक्तिरेव अत्र उक्ता। आपातः आपादशब्दस्य प्रयोगः यत्र प्रसङ्गः तत्रैव आपादनम्, अर्थात् तर्कः यत्र भवति तत्रैव आपादनम् इत्युच्यते। परन्तु एतत् प्रकरणम् अपेक्षते। तृतीयः प्रश्नः अत एव न तत्त्वज्ञानकार्यत्वाद् अनित्यमिति वाच्यं विशेषगुणोच्छेदस्य प्रध्वंसरूपत्वात्। एतदपि अहम् एकवारम् एतस्य प्रश्नस्य मूलं पश्यामि। तद् दृष्ट्वा एव अहं व्योमवती ग्रन्थम् उपस्थाप्य मूलं दृष्ट्वा अहम् उत्तरं प्रदातुं प्रयासं करिष्यामि। अतः तत्र भवान् अत्र अस्ति चेत् एतं प्रश्नं विवरयितुं शक्नोति। अहं तदनुसारम् उत्तरं विवेचयामि। अत्र अस्ति वा? अत्र अस्ति चेत् योजयितुं शक्यते। उषा सर अत्र सः महोदय अस्ति चेत् अत्र तं योजयतु। यस सर इति अत्र अस्ति, ऐ एम् हियर् इति अत्र अस्ति, तं योजयतु। आम् यस सर, धवल पटेल महोदय। हाँ यस सर, I'll just make him panelist. Hari Om, you should be able to talk. नमो नमः महोदय। नमो नमः। प्रकरण प्रदर्शनानन्तरमेव वयं चर्चां कुर्मः।
I would not be able to express myself so well in Sanskrit. Okay. No. Sir, we can read Vyomavati and Kiranavalli and other places where I am feeling some difficulties. And I'm jotting down the issues just to remember that I have not forgotten or mujhe pata hai. So this is just to ask, whenever you get free time, we can discuss this. So I think it would not be in the spirit of the class currently. Yeah, no, still those sometimes these kinds of question will throw some light on the main the theme. Definitely, you are most welcome to pose those questions so that we can really understand the concepts in a better way. So such questions are encouraged. Definitely, but these are the questions which need to be answered only in the context of the entire paragraph. True, sir. I completely agree. So I think I need those passages. Yes. If you send me the entire text, then I will go through that and I will come back with the. But if you want to give any explanation, and then I can really try to understand that. For example, we have I can show the questions here. If you want to explain that. So, for example, Vyomavati. Vyomavati, two questions are Nishreyasam Anityam Karyatva Anityam Tadanityam Katavat at Nishreyasam Anityam Ko doshaha kacha upadhihi. Then Sir, this question was in the context that moksha or upvarg or nishreyas yes, is yes, nitya. yes. So if that is nitya, nishreyasa means, and at the same time the Shastrakar says tattva jnanan nishreyasa. Tattva jnanat, so nishreyasa would be caused by tattva jnana. So nishreyasasya karyatvam, how can we stop that from being called a karya? Yes. So it is caused by tattva jnana. Yes. So if that is caused, then it has to be anitya. But we all, in all shastras, we presume that it is nitya. Yes. So Yes, this you is are his right. question. Yes, you are right. You are right. You are right. So, Tattvajnana Karyatvad Anityam, when Nishayasa is Anitya, then how can you say that this is Tattva? If it is Janya by Tattvajnana, definitely it is Anitya. You cannot say it is Nitya. Nishayasa is not Nitya. Yes. I'll definitely go through this context and then I'll. Yes. Ateva Thank you, sir. And second point also same. Pratibandhakatvena. I think I need this entire paragraph. Yes, Then, sir, I'll send across. yes, yes. Okay. Definitely. So thank you for asking such nice questions. And today's questions were also very nice. No, they are really. I think you are answered with that Samoy and Samoy in the context Sir, of. I got the answer, sir. Thank you very much. Okay. Thank you. Any other question? Annesham. तर्हि अद्यतन प्रकरणं समाप्तं धन्यवादः. Thank you, sir. Thank you so much. Namaskar.